मांगल्याधिष्ठान देवताभ्यो नमो नमः। दं पृथ्वी तत्त्वात्मने गन्धं परिकल्पयामि, आकाश तत्त्वात्मने पुष्पं परिकल्पयामि, किं वायु तत्त्वात्मने धूपं परिकल्पयामि, दं तेजस्तत्त्वात्मने दीपं परिकल्पयामि, अमृत तत्त्वात्मने अमृतरसनैवेद्यं परिकल्पयामि। अष्टापदे नवपदे बभूवशे सहस्राक्षरा परमेर्जोमन् मांगल्य गौरी देव्यै नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि। अक्षतृवेण नवरत्नगजरहेम सिंहासनार्थम् अक्षतान् समर्पयामि। पादयोः पाद्यौ पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। औपचारिकस्नानं समर्पयामि। वस्त्रार्थम् अक्षतान् समर्पयामि। उपवीतार्थम् अक्षतान् समर्पयामि। दिव्यपरिमलचन्दनं समर्पयामि। हरिद्रादिकुङ्कुमाविलेपनं समर्पयामि। ओम अक्षतैः कुङ्कुमैश्च पूजयामि। कुङ्कुमपूजा। ओम भवस्य देवस्य पत्न्यै नमः। ओम सर्वस्य देवस्य पत्न्यै नमः। ईशानस्य देवस्य पत्न्यै नमः। पशुपते देवस्य पत्न्यै नमः। रुद्रस्य देवस्य पत्न्यै नमः। उग्रस्य देवस्य पत्न्यै नमः। भीमस्य देवस्य पत्न्यै नमः। महतो देवस्य पत्न्यै नमः। सांगसपरिवार समेत श्री गौरी देवताभ्यो नमो नमः। मांगल्याधिष्ठान देवताभ्यो नमो नमः। नानाविध परिमल पत्र पुष्पाक्षतान् समर्पयामि। धूपमाघ्रापयामि। साक्षात् प्रत्यक्ष दीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। पूर्णं ददाते तथव्यासानेते एकधा ब्रह्मणमुपहरते एकस्य वैजमानायुस्तेजो ददाते। हर नमः पार्वती पतये हर हर महादेव। వాయిద్యం అమ్మా ఒక్క మాట చెప్తున్నానమ్మా. ఇప్పుడు మనం ఎలాగైతే కూర్చున్నామో మాట తప్పొద్దు. త్రికరణ శుద్ధిగా మనం ఈ యొక్క కార్యక్రమం చేస్తున్నాము. ఎవరు కూడా లేవద్దు. ఎమ్మ లేస్తారనుకోండి పిల్లలకి వృద్ధులకి ఇబ్బంది పడతారు అనవసరంగా. ఎట్లాగో అందరం వచ్చి దర్శనం చేసుకుంటూ ఉంటాము, ఇక్కడ దాకా వస్తాము. దయచేసి ఎవరు కూడా లేవకుండా లేవన్నప్పుడు ఒక్కసారి